नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् अस्माभिः आगमविषये गमुट् आगमविषये अस्माभिः सूत्रं पठितं गमोरस्वादचि गमुं नित्यमिति कृत्वा ततः अनन्तरं सुट् आगमसम्बन्धिनी अस्माभिः सूत्राणि पठितानि तेषां सुट्परिभ्यां करोतौ भूषणे इति एकं सूत्रं महत्त्वपूर्णं सूत्रं वर्तते। अनेन सूत्रेण किं भवति यदि करोति इति धातु वर्तते सः भूषणार्थे यदि उपयुज्यते तस्मात् धातोः प्राक् यदि सम उपसर्ग अस्ति चेत् तत्र सुट् आगमः भवति तेन किं भवति संस्करोति इति रूपं जायते तथैव परिष्करोति इति अपि रूपं भवति। संस्करोति संस्कृतं संस्काराः संस्कृतिः इत्यादिकं सर्वं तथैव परिष्करोति परिष्कारः परिष्कृतिः इत्यादिकं सर्वं ज्ञातव्यं। महत्त्वपूर्णं सूत्रमासीत् तत् स्मर्तव्यं। ततः समस्सूटि इति एकं सूत्रं समः स्थाने समः यः शब्दः उपसर्गः तस्य मकारात् रुः भवति कदा सुटि परे सति सुडागमे परे सति यदि सम उपसर्गस्य अनन्तरं सुट् वर्तते चेत् तत्र ऋत्वं भवति इति अर्थः। चेत् तेन किं भवति सं र स्कर्ता। ततः अग्रिमं सूत्रमपि पठितम् आसीत् अत्र अनुनासिकपूर्वस्य तु वा ततः अनुनासिकात् परोनुस्वारः इति सूत्रद्वयं युगपत् आगच्छति। युगपत् न किन्तु क्रमेण आगच्छति। तेन किं भवति यः सम उपसर्गात् उपसर्गमध्ये यः मकारः तस्य किं भवति तस्य स्थाने अनुनासिकः भवति। मकारस्य अनुनासिकः वक्तव्यः इति तेन संस् इति रूपं जातं। र तथैव अवशिष्यते सः कंटिन्यू भविष्यति स्कर्ता। तथैव अनुनासिकात् परः अनुस्वार तत्र आदेशरूपेण आगमरूपेण करणीयः। अत्र मकारस्य किं भवति अनुस्वारः भवति इति अर्थः। तेन सं र स्कर्ता इति रूपं जातं। ततः खरवसानयोर्विसर्जनीयः। एतावता स्थितिः आसीत् गतसूत्रेण एव कृतं। ततः इदं सूत्रम् आगच्छति। इदं सूत्रं किं वदति खरि अवसाने च खरि परे सति निमित्तम् अस्ति खर् नाम हार्ड कॉन्सोनेंट्स। यदि हार्ड कॉन्सोनेंट्स परे वर्तन्ते चेत् पदान्तरेफस्य अधुना सम इति उपसर्गः तस्य उपसर्गस्य पदसंज्ञा भवति एव इति कृत्वा सम प्लस रकारः आसीत् अत्र उपरि प्रदत्तः खलु अत्र तत्र रकारः अस्ति तस्य रकारस्य विसर्गः भवति बाय खरवसानयोर्विसर्जनीयः एवं रूपम् अधुना जातं। ततः अनन्तरं वार्तिककाराः वदन्ति सम्पुङ्कानां सो वक्तव्यः। अत्र सं सम्बन्धी यदि किमपि सकारः सं सम्बन्धी यदि किमपि कार्यं वर्तते पुं सम्बन्धी किमपि कार्यं वर्तते अथवा कान् इति शब्देन सह किमपि कार्यं वर्तते चेत् तत्र सकार एव कर्तव्यः। गतकक्षायां मया प्रमादात् एकस्य सकारस्य लोपः कृतः आसीत् किन्तु तत्र उभयता सकारः आवश्यकः। तत् अहं क्षन्तव्यः तस्य कृते किञ्चित् पुनः अवगच्छन्तु। अत्र यः सकारः सः तथैव अवशिष्यते किन्तु विसर्गस्य पुनः सकारः एव वक्तव्यः इति वार्तिकस्य अर्थः। सम्पुङ्कानां सो वक्तव्यः इत्यस्य कः अर्थः विसर्गः यः कृतः खलु तत्र विसर्गस्य स्थाने पुनः सकार एव वक्तव्यः सकार एव तत्र आवश्यकः इति कृत्वा अत्र एवं रूपसिद्धिः जायते। एवम् एकवारं चिन्तनं कुर्वन्तु। एतावता स्पष्टम्। अग्रे सरामः अधुना।
अग्रिमं सूत्रमस्ति पुमः खय्यं परे इति सूत्रम्। अधुना वार्तिककारैः किं वक्तमासीत्? सम्पुङ्कानां सो वक्तव्यः इति। सम संबंधी यदि कार्यमस्ति, पुं संबंधी यदि कार्यमस्ति, तथा कान संबंधी सम संबंधी कार्यम् अस्माभिः दृष्टं संस्कर्ता इत्यत्र। व्हाट अबाउट पुं? अधुना पुम संबंधी कार्यं ते प्रददाति, आचार्यः प्रददाति। सः वदति पुमः खै अम्परे इति सूत्रस्य पदच्छेद। पुमः खै अम्परे, पुमः अपि रुः भवेत् इति अर्थः। कदा? खै अम्परे इति उक्तम्। अधुना खै अम्परे इत्यस्य कः अर्थः? तथा तस्य कृते किञ्चित् अवधानम् आवश्यकं। पश्यन्तु पूर्वत्र सिद्धं संहितायाम् इति सूत्रस्य अधिकारे, पूर्वत्र सिद्धम् इत्यस्य अधिकारे, संहितायाम् इत्यस्य अधिकारे तत्र सूत्रम् आगच्छति। अष्टमाध्यायस्य तृतीये पादे प्रथमं सूत्रं मतुवसो रु सम्बुद्धौ इति। तस्मात् सूत्रात् रु इत्यस्य अनुवृत्ति अत्र भवति। अम्परे खै पुमः रुः इति रुपदं कुतः आनीतम् इति चेत् अस्मात् सूत्रात् अष्टाध्यायीक्रमेण यदि पश्यामः चेत् मतुवसोरु सम्बुद्धौ इत्यस्मात् सूत्रात् अयं ऋकारः आगतः। ततः अत्र अनुनासिकपूर्वस्य तु वा इत्यस्मात् सूत्रात् अपि तत्र सूत्रार्थे अयम् अर्थः सूत्रार्थः आगच्छति एव, अत्र अनुनासिकपूर्वस्य तु वा इत्यस्य। ततः पुमः खय्यं परि इति सूत्रं वर्तते। अधुना इदं सूत्रं किं विददाति इति चेत् पुं संबंधी मकारः आवश्यकः। पुं संबंधी मकारः अथवा अलन्त म इति स्थापनीयः अत्र। तस्य स्थाने किमपि विधीयते। किं विधीयते? रुः, रुः विधीयते। किन्तु सः कदा भवति? यदा निमित्तं किं स्यात्? खय प्रत्याहारस्थ कश्चन वर्णः अग्रे भवेत्। तस्मिन् खय प्रत्याहारे अपि किं भवेत्? अं प्रत्याहारस्थ कश्चन वर्णः। अं प्रत्याहार नाम किम्? एकनिमेषम् अत्र किञ्चित् ध्वनिं करोति मम व्यजनम्। आपतत् शिरसि। अस्तु। हाँ, खय प्रत्याहार नाम किम्? ख फ छ ट त च ट तौ कपय नाम किम्? प्रत्येक वर्गस्य द्वितीयाक्षरं तथा प्रथमाक्षरं क ख च छ ट ठ त थ प फ इत्यादिकं। ततः अनन्तरम् अं स्यात् नाम किम्? तत्र कश्चन ककारमध्ये, खकारमध्ये, चकारमध्ये, छकारमध्ये स्वरादिकं स्यात्, अथवा कश्चन अपरः वर्णः अपि यर लव इत्यस्थः कश्चन स्यात्, अथवा यमङ्गणनम् इत्यस्य कश्चन तत्र वर्णः भवेत् इति अर्थः। अधुना उदाहरणे अस्य उपयोगः पश्यामः। कथम्? अम्परे भवन्तः जानन्ति अम्परे इति सप्तमी विभक्ति वर्तते। अम्परः यस्य, अम्परः विद्यते यस्मात् इति वक्तुं शक्यते। कस्मात्? खै। खय इत्यस्य अनन्तरं यदि अम् अस्ति इति तस्य अर्थः। खय इत्यस्य कः? वर्गस्य प्रथम द्वितीयाक्षरं क ख च छ ट ठ इत्यादिकम्। अम् इत्यस्य कः अर्थः? सर्वेपि स्वराः य र ल व इति, तथा अनुनासिकाः यमङ्गणनं ङ य न न म एते वर्णाः अम् इति। अधुना पुमः नाम किं? पुम् इति शब्दविशेषः वर्तते। तस्य शब्दस्य कः आदेशः? रुः इति वक्तव्यं। रु नाम किं? तत्र केवल रकारः अवशिष्यते। अधुना शब्दः अस्ति पुं प्लस कोकिलः। पुं प्लस कोकिलः। तत्र किं भवति? अधुना पुम् इति शब्दविशेषः अपि अस्ति, पुमः इति। तस्य अनन्तरं ककारः अस्ति,
यः ककारः खय प्रत्याहारे आगच्छति, खय प्रत्याहारे आगच्छति खलु। ततः अनन्तरम् ओ अस्ति, ककारात् परम् ओ अस्ति, ओकारः अम् मध्ये आगच्छति वा इति प्रश्नः। सर्वेपि स्वराः अम् इति कथनेन तु आगच्छन्ति एव इति कृत्वा अधुना कंडीशन मैच भवति। पुं संबंधी पुं शब्दः अपि अस्ति, ततः अनन्तरं खय प्रत्याहारस्थ ककारः अस्ति, ततः परम् अम् प्रत्याहारस्थ ओ इति वर्णः अपि अस्ति। तेन किं भवति, ऋत्वं भवति। अधुना यस्य कृते विहितं तस्य विहितं पुं र कोकिल मकारस्य स्थाने तत्र रकारः विधीयते। अधुना अग्रिमं रूपं किं पश्यन्तु, एवं सर्वं भविष्यति। पुं प्लस कोकिलः, ततः पुं ऋ कोकिलः, रकारात् परम् अनुनासिक तथा अनुस्वार आगमः भवति। तेन पुं ऋ कोकिलः, पुं ऋ कोकिलः इति रूपद्वयम्। ततः तस्य रकारस्य किं भवति, खरवसानयोर्विसर्जनीयः इति सूत्रेण रकारस्य विसर्गः भवति। अधुना रकारात् परं तस्य वार्तिकं किम् उक्तमासीत्, सम्पुङ्कानां सो वक्तव्यः इति वार्तिकं। तेन वार्तिकेन किं रूपं, पुंस्कोकिलः इति एकं रूपं, पुंस्कोकिलः इति अपरं रूपम्। एकं रूपम् अनुनासिकसहितम्, एकं रूपम् अनुस्वारसहितं, तावदेव। अत्रापि वस्तुतः ऋत्वं कस्य आगमरूपेण अस्ति इति कृत्वा अत्रस्थः मकारः न त्यक्तव्यः। मकारस्य स्थाने अनुस्वारः कर्तुं शक्यते। इदं स्पष्टम्? अग्रिमं सूत्रम्, नश्छव्य प्रशान् इति सूत्रम्। अस्य सूत्रस्य अर्थः अम् परे छवि नान्तस्य पदस्य रूः न तु प्रशान् शब्दस्य। सरलम् एतदपि। एतत् सूत्रं किं वदति, नकारान्त यदि पदं वर्तते, नकारान्तपदस्य ऋत्वं करणीयं, किन्तु अस्य कृते निमित्तं किम् उक्तं, छवि छौ प्रत्याहारः अग्रे स्यात्। अधुना छौ मध्ये किं किम् आगच्छति, छौ प्रत्याहारे वदन्तु। करेक्ट, छ ठ थ च ट त इति षड्वर्णाः आगच्छन्ति। अस्तु, ततः अनन्तरं किं स्यात्, अम् प्रत्याहारः स्यात्। नाम छौ प्रत्याहारः स्यात्। छौ प्रत्याहारात् अनन्तरं तत्र अम् प्रत्याहारस्य कश्चन वर्णः तत्र भवेत् इति अर्थः। पुनः तथैव मतुवसोरुः ततः रु आगच्छति। अत्र अनुनासिकपूर्वस्य तस्यापि अनुवर्तनं भवत्येव। पुमःखय्यं परे इत्यस्मात् सूत्रात् अम् परे इति अनुवर्तते। अत्र सूत्रार्थे अम् परे इति शब्दः पुमःखय्यं परे इत्यस्मात् सूत्रात् आगच्छति। ततः रु इति पदम्, अत्र यत् रूपदम् आगतं तत् मतुवसोरु सम्बुद्धौ इत्यस्मात् आगच्छति। एतत् सर्वं ज्ञातव्यं। ततः नः छवि अप्रशान् इति पदच्छेदः कर्तव्यः। नः नाम किं, पदान्ते यदि नकारः वर्तते, पदस्य अन्ते यदि नकारः वर्तते। छवि नाम सप्तम्यन्तं पदं वर्तते, छवि परे सति, किन्तु कीदृशः छवि, सूत्रार्थे एवमपि स्पष्टं क्रियते, अम् परे छवि। किन्तु प्रशान् इति शब्दः अपि नकारान्तः अस्ति, तत्र भवति वा, ते वदन्ति प्रशान् इति शब्दं विहाय अन्यत्र सर्वत्र यत्र कुत्रापि पदान्तनकारः अस्ति तत्र सर्वत्र रु भवति एव इति अर्थः। किन्तु अप्रशान्
इति कथनेन प्रशांत शब्दं न स्वीकर्तव्यः, सः त्याज्यः इति अर्थः, न तु प्रशांत शब्दस्य इति अर्थः। उदाहरणं पश्यामः, तत्पूर्वं पुनः एकवारम् अस्य स्थितिम् अवगच्छामः। पदान्त यदि नकारः वर्तते तस्य स्थाने रु इति आदेशः भवति, किन्तु निमित्तं किं? छौ अम्। तत्र छौ प्रत्याहारस्थ कश्चन वर्णः भवेत्, ततः अनन्तरं देयर शुड बी अम् to support that, right? Either there would be any vowel or antastha varna, nasal varna, then there should be rutvam, right? Now let's understand the example. nah iti षष्ठ्यन्त पदम यत्र आदेश आगमादिकं भवति, छवि इति निमित्तं वर्तते, अप्रशांत प्रथम विभक्ति, सह ऋत्वं यदा करणीयं तत्र प्रशांत शब्दः पूर्वं न स्यात्, नाम यद्यपि प्रशांत शब्द नकारान्त किन्तु सः त्याज्यः इति अर्थः। अस्तु, उदाहरणं किं? चक्रीन् प्लस त्रायस्व। चक्रीन् प्लस त्राय, हे चक्रीन् त्रायस्व, अस्माकं रक्षां कुरु इति अर्थः, अस्मान् रक्षतु इति अर्थः। हे चक्रीन् पदान्त शब्द वर्तते, पदस्य अन्ते नकारः अस्ति, नकारात् परं किम् आवश्यकं? ते वदन्ति छौ प्रत्याहारः भवेत् तत्र। छौ ट इति छौ प्रत्याहारे आगच्छति वा इति प्रश्नः। तकारः, तकारः अस्ति, छ ठ त तकारः अस्ति, छ ठ थ च ट त तकारः अस्ति, ततः अनन्तरम् अम् प्रत्याहारस्थ कश्चन वर्ण। अम् प्रत्याहारे किं किं भवेत्? स्वराः भवन्ति, स्वराः भवन्ति, य र ल व एते अन्तस्थाः वर्णाः भवन्ति, तथा यमङ्गननम् एते नेजल कॉन्सोनेंट्स अपि भवन्ति। य रकारः तत्र अस्ति इति कृत्वा सर्वं तत्र कंडीशन मैच भवति। पदान्त नकारः वर्तते, नकारात् परं छौ प्रत्याहारस्थ तकारः वर्तते, तकारात् अनन्तरम् अम् प्रत्याहारस्थ रकारः अपि अस्ति, त्र इत्यत्र त अस्ति, र अस्ति इति कृत्वा तस्य नकारस्य स्थाने रकार आदेशरूपेण अत्र भवति। तेन किं? चक्रीर्त्रायस्व इति रूपं संजातम्। अधुना यत्र यत्र रकारः ऋत्वप्रकरणं भवति तत्र तत्र अत्रानुनासिकपूर्वस्य तु वा इति एकं सूत्रं, ततः अपरम् अनुस्वारविधायकं सूत्रम्। उभयता ज्ञातव्यम्। अनुनासिकस्य पूर्वस्य तु वा, अत्रानुनासिकपूर्वस्य तु वा, तत् सूत्रम् एकवारं दर्शयामि। अनुनासिकः पूर्वस्य तु वा इति द्वितीयं सूत्रम्, ततः अनुनासिकात् परोनुस्वारः इति द्वितीयं सूत्रम्। रुप्रकरणे इदं सूत्रं पौनः पुन्येन आगच्छति। यत्र कुत्रापि ऋत्वं भवति तत्र तत्र अनुनासिकः तथा अनुस्वार कर्तव्यः एव। अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण अनुनासिकः आदेशः भवति, तेन चक्री अनुनासिक बिंदी स्थापिता, र त्रायस्व इति एकं रूपं जातं। ततः अनुनासिकात् परोनुस्वारः इति सूत्रेण तत्र अनुस्वारः अपि स्थापितः। ततः अनन्तरं किं भवति? रकारस्य विसर्गः भवति। केन सूत्रेण? विसर्गः। अस्माभिः उदाहरणद्वयम् अस्माभिः दृष्टं खलु? हाँ, खरिपरे सति भवति सूत्रं किं? खरवसानयोर्विसर्जनीयः इति सूत्रं। तेन विसर्गः अभूत् चक्री, विसर्गः त्रायस्व, तथैव अग्रिममपि। अधुना किं भविष्यति वदन्तु? विसर्गस्य पुनः
सकारः भवति। विसर्जनीयस्य सः तत्र सम्पुङ्कानां स्ववक्तव्य इति वार्तिकम् आगच्छति वा इति मम वस्तुतः प्रश्नः भवति वा। सम्पुङ्कानाम् इति वार्तिकम् अत्र आगच्छति वा। अत्र Mahoday, your voice is breaking. now is it fine? Am. Okay. चक्रिं त्रायस्व इत्यत्र सम्पुङ्कानां स्ववक्तव्यम् इति वार्तिकम् आगच्छति वा इति मम प्रश्नः। यदि नागच्छति चेत् किमर्थं नागच्छति इति अपि अपरः प्रश्नः। अत्र आगच्छति कस्मात् सरलं वर्तते। सं तत् वार्तिकं किं वदति। सं पुं कानां नाम सं सम्बन्धि यदि कार्यम् अस्ति, पुं सम्बन्धि यदि कार्यम् अस्ति, अथवा कान् इति शब्देन सह यदि कार्यमस्ति चेदेव तस्य प्रवृत्तिर्, अन्यथा न इति तस्य अर्थः। चेत् अत्र सकारः कर्तव्यः चेत् किं केन विसर्गसन्धौ इदं सूत्रम् आगमिष्यति। विसर्जनीयस्य सः विसर्गस्य सकारः भवति कदा पुनः खरिपर्ये सति इति उच्यते। खरिपर्ये सति विसर्गस्य अपि सकारः भवति इति अर्थः। तेन किम् अधुना विसर्गस्य स्थाने सकारः चक्रिंस्त्रायस्व चक्रिंस्त्रायस्व इति रूपद्वयम् अवगतम्। अत्र प्रश्नाः भवेयुः। चक्रिंस्त्रायत्व चक्रिंस्त्र त्रायस्व चक्रिंस्त्रायस्व इति तत्र किमपि प्रष्टव्यम् अस्ति। अस्य प्रयोगः बहुवारम् अस्ति ग्रन्थेषु। विसर्ग जाऊन तिथे स आला का ते विसर्गाच्या जागेवर स आला। विसर्गस्य स्थाने सकारः भवति। म्हणते चक्रिंस्त्राय। अत्र अन्यदेकं सूत्रम् अस्ति विसर्जनीयस्य सः इति सूत्रेण। तत्र सम्पुङ्कानां स्ववक्तव्य इति सूत्रेण तत्र सकारः नागतः। अन्यदेव सूत्रम् अस्ति, अग्रे पठिष्यते अस्माभिः, विसर्गसन्धौ पठिष्यते। Like according to Shiksha Shastra, what is the difference for pronunciation of what Chakrinsrayasva and Chakrinsrayasva? यत्र अनुनासिकः अस्ति, अनुनासिकस्य उच्चारणवेलायाम् अस्माभिः सूत्रं पठितं। मुखनासिका वचनोनुनासिकः नाम उच्चारणं मुखसहित नासिकया भवति। यथा चक्रिंस्त्रायस्व तत्र त्रायस्व इति वदामः, किन्तु अनुस्वारस्य उच्चारणं तत्र मुखेन न भवति। केवलं चक्रिंस्त्रायस्व नासिकया उच्चार्यमाणः अनुस्वारः भवति। तत्र मुख इत्यस्य साहाय्यं न भवति। चक्रिम् इति न वदामः वयं। चक्रिंस्त्रायस्व केवल नासिकया उच्चार्यमाणः अनुस्वारः। अनुस्वाराला अनुनासिक पण असं म्हणू शकतो का? हे अनुनासिक असं आपण म्हणू शकतो। ओके, अग्रिमं सूत्रं अग्रे सरामि। नश्चव्य प्रशान्त तत्र अधुना दलकृत्यं पश्यामः। तत्र प्रशांत शब्द किमर्थं स्थापितम् इत्यादिकं सर्वम् अधुना सूत्र भवतां पुस्तके अस्ति एव। अप्रशान्त किम् अप्रशान्त इति किमर्थं वक्तव्यं। सूत्रार्थे भवद्भिः इदं रूपम् अथवा सूत्रे इदं रूपं भवद्भिः स्थापितं। नः छवि अप्रशान्त इति भवद्भिः लिखितं। पूर्वपक्षः शंकां करोति, नः छवि
अप्रशान् तत्र सूत्रमध्ये अप्रशान् इति शब्दः किमर्थं स्थाप्यते तस्य का आवश्यकता केवलं नः छवि इत्येव सूत्रं कुर्वन्तु किमर्थं प्रशान् शब्दं स्थापयन्ति इति प्रश्नः तस्य कृते उत्तरं किं यच्छन्ति प्रशान्तनोति यदि कुत्रापि प्रशान् शब्दः आगच्छति ततः अनन्तरं यद्यपि छौ प्रत्याहारः अम्परच्छवः विद्यते तत्र अस्माभिः रकारः न विधातव्यः रकारः ऋत्वं न विधातव्यः ऋत्वं न करणीयम् यदि ऋत्वं क्रियते चेत् तत्र अनिष्टं रूपं भवति अस्माभिः रूपम् इष्टं रूपं किम् अस्ति प्रशान्तनोति इति इष्टं रूपम् अस्ति यदि तत्रापि यदि अप्रशान् इति रूपं सूत्रे न स्थाप्यते चेत् अत्रापि नकारान्तपदमस्ति नकारान्तं पदमस्ति इति कृत्वा तत्र अनेन सूत्रेण ऋत्वं भवति ऋत्वम् अस्ति चेत् पुनः पूर्वम् अनुनासिक अनुस्वार पुनः रकारस्य विसर्गः इति कृत्वा प्रशांस्तनोति इति अनिष्टं रूपं भवति तत् अस्माभिः न अपेक्षते इति कृत्वा अनिष्टरूपवारणाय अस्माभिः किम् उच्यते अप्रशान् नाम प्रशान् शब्दं विहाय अन्यत्र यत्र यत्र नकारान्त शब्दः अस्ति तत्र तत्र भवन्तः नश्चव्यप्रशान् इति सूत्रेण ऋत्वादेशः कर्तुं पारयन्ति इति अर्थः क्लियर् स्पष्टं पुनः एकवारं हिन्दीभाषया अथवा आङ्ग्लभाषया वदामि पूर्वपक्षी is questioning that why are you putting a prashan shabda in between that sutra just put it nah chavi nash chavi that much is sufficient why you are unnecessarily adding a prashan shabda if you are adding what is the purpose of that so simple Panini ji wants to say that we expect prashantanoti form not prashanstanoti form that would be anishta ishta form sadhu form or shuddha form is prashantanoti to get that form we need to put a prashan shabda if we do not put a prashan shabda then this nakara is going to get rutva by nash chavi by this much sutra and if that will be rutva then there will be anunasika anuswara rutva and that rakara will change into sakara and it will become prashanstanoti iti tattu asmabhiः न अपेक्षते tad anishta rupa varnaya to remove that anishta rupam we have to put a prashan iti padam right now another question प्रशान्तनोति किम् प्रशान्तनोति हाँ प्रशान्तनोति इत्यस्य अर्थः न दत्तः वा नास्ति खलु तनोति इत्यस्य व्याप्ति इति अर्थः भवति प्रशान् इत्यस्य अर्थः द्रष्टव्यः निमेषमेकम् अहं निमेषात् दर्शयामि भवतां पुस्तके तत्र ये रेफर् कुर्वन्ति पुस्तकं रूपावर्या इत्यादिकं तेषां सकाशे कमेण्ट्री इत्यादिकं वर्तते ते द्रष्टुम् अर्हन्ति यदि कश्चन एतादृशः प्रश्नः पृच्छति चेत् प्रशान्त शब्द खलु ठीक आहे सर नंतर सांगितलं तरी चालेल प्रशांत इति शब्दस्य कः अर्थः भवितुमर्हति शान्तिं तनोति इत्यादिकं किमपि भवेत् अहं दृष्ट्वा वदिष्यामि स्थापयामि अहं लिखित्वा स्थापयामि वदिष्यामि अस्य अर्थं
अस्य कदापि विचारः न कृतः प्रशान् इति शब्दस्य। अस्तु, प्रशान् इति नान्तं पदमस्ति, ततः अनन्तरम् अम् परक् छौ प्रत्याहारः अग्रे वर्तते। यद्यपि अम् परक् छौ प्रत्याहारः अस्ति तथापि तस्य नकारस्य स्थाने ऋत्वं न करणीयम् इति कृत्वा अप्रशान् इति शब्दः तत्र सूत्रार्थे स्थापितः, सूत्रे स्थापितः। पदस्य इति किम् इति अपरा शङ्का। भवद्भिः पदस्य इति किमर्थम् उक्तं? पदान्त एव नकारः अपेक्षते इति किमर्थम् उक्तम् इति प्रश्नः। Why you are putting that particularly padasya iti shabda in sutra or sutrartha? Why it should be padanta? That is the question. Now they are giving the example. Hanti. Han iti dhatu. ततः तिगंत प्रत्ययाः तिप्तज्जि सिप्तस्थ एते वर्तन्ते खलु धातु प्रत्ययाः। हन् इति धातु वर्तते, तस्य पदसंज्ञा नास्ति। नाम किं? सः अपदान्त वर्तते। ततः अनन्तरं तकारः अस्ति, छौ प्रत्याहारस्थ वर्तते एव। ततः इ इति अम् प्रत्याहारे अपि अस्ति, किन्तु यदि पदस्य इति पदं सूत्रे न स्थाप्यते, इति पदं यदि नास्ति चेत् अत्रापि नकारस्य स्थाने किं भवेत्? ऋकारः प्राप्नुयात्। ततः किं भवेत्? पुनः अनिष्टरूपं भवति। तद् अनिष्टरूपवारणाय पदस्य इति पदम् आवश्यकम्। Right? Is it clear? They are saying why you are putting padasya, this pada in this sutrartha. Simple. They are saying you just make ampare chavi nantasya ruhu nakarantasya ru bhavet तावदेव वक्तव्यम् इति ते वदन्ति चेत् तत्र का समस्या आपतति? यदि पदस्य, if we do not put this pada in sutra, this word in sutra, then what would happen? कोऽपि नान्त शब्दः भवेत्, तस्य स्थाने रकारः प्राप्नुयात्। Whenever there is a nakaranta shabda, any shabda, whether that is pada or not, doesn't matter. Then what will happen? Here han, there was a nakara. Even though that is not padanta, there also rutvam will happen and there will be anishtarupam. Something else, hansti, tadruk kimapi rupam tatra bhavishyati. तद अस्माभिः न अपेक्षते। अस्माभिः किम् अपेक्षते? हन्ति, हतः घ्नन्ति इति रूपम् अस्माभिः साधनीयं, तदेव इष्टम् इति कृत्वा पदस्य इति पदं नितान्त आवश्यकः अस्मिन् सूत्रार्थे इति अर्थः। अवगतम्? अत्र प्रश्नाः सन्ति चेत् प्रष्टव्याः। अस्ति वा? प्रश्नः अस्ति वा? नास्ति चेत् अग्रे सरामि। अग्रिमं सूत्रं चतुर्षु निमेषेषु द्रष्टुं पश्यामः, भवति चेत् साधयामः। अग्रिमं रूपं विसर्जनीयस्य सः इदम् अत्रैव आगच्छति वा? इदम् ओके, अत्रैव मया प्रमादात् पुनः विसर्गसन्धौ इति उक्तं, किन्तु अयं नियमः विसर्गसन्धिसम्बन्धी वर्तते इति स्मर्तव्यं, तावदेव। अस्तु, अस्य व्याख्यां पश्यामः। विसर्जनीयस्य सः इति सूत्रं, सूत्रार्थः खरि, तावदेव तैः प्रदीयते। यतोहि सर्वं स्पष्टमस्ति। विसर्जनीयस्य षष्ट्यन्तरूपम् अस्ति, तस्य स्थानौ सकारः आदेशरूपेण विधीयते, किन्तु कदा निमित्तमस्ति? खरि, खरि परे सति विसर्गस्य सः, विसर्जनीय इत्यस्य अर्थः कः? विसर्गः। विसर्गस्य सकारादेशः भवति कदा? खर् प्रत्याहार नाम कठोरवर्णः यदि परः अस्ति, परे यदि कठोरवर्णः अस्ति चेत् तत्र विसर्गस्य सकारः, पुनः तदेव रूपम् अन्तिमं रूपं साध्यते। चक्रिन्त्रायसु उदाहरणं तदेव। ततः सर्वं नश्चव्यप्रशान् इत्यनेन ऋत्वं भवति। अनुनासिक अननुनासिक इत्यनेन बिन्दी आगच्छति, अनुस्वारः आगच्छति। अत्र अननुनासिक अथवा अनुस्वारः वक्तव्यः, अनुस्वारः वस्तुतः वक्तव्यः। चक्रिंस्त्रायस्व, पुनः तस्य
रकारस्य विसर्गः भवति वा खरवसानयोर्विसर्जनीयः। अधुना एवं स्थितिः आसीत्, एतावत् तत्र कार्यम् अभूत्। ततः अनन्तरं वस्तुतः अस्य सूत्रस्य आवश्यकता अस्ति इति कृत्वा अस्मिन्नेव प्रकरणे हल्सन्धिप्रकरणे तद् आनीयते। सूत्रमस्ति विसर्जनीयस्य सः, तेन किं भवति, विसर्गस्य सकारादेशः भवति, खर प्रत्याहारे पर्यसति, तावदेव। चक्र्युंस्त्रायस्व, चक्रींत्रायस्व इति अर्थः, तावदेव। अद्य अत्रैव विसर्जनीयस्य सः इति सूत्रेण सह वयमपि कक्षां समापयामः। अग्रिमाणि सूत्राणि कक्षाद्वयम् अपेक्षते इति मन्ये अहं। न, एकस्याम् एव कक्षायां वयं समापयामः। ततः हल्सन्धि प्रकरणं समाप्तिं यास्यति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम श्री गुरुभ्यो। हरिः ओम। धन्यवाद।